भूषसारे उच्यते शब्दस्तावत् शाब्दबोधे भासते नसोऽस्ति प्रत्ययो लोके यः शब्दानिगमादृते अनिमित्थमिव ज्ञानं सर्वं शब्देन भासते शाब्दबोधासङ्गतिश्चेदि सोऽपि प्रातिपदिकार्थः न च लक्षणया निर्वाहः निरूढलक्षणायाः शक्ति अनतिरेकात् जपगणदशमुच्चारय इत्यादौ शक्याग्रहेण शक्यसम्बन्धरूपलक्षणाय अग्रहाच्च अज्ञातायाश्च वृत्तेरनुपयोगात् गावमुच्चारय इत्यादि भाषाशब्दानाम् अनुकरणे साधुत्वा संप्रतिपत्तेः तेषां शक्त्यभावेन परनये लक्षणाय असम्भवाच्चेत्यभिप्रेत्य षोडशापि क्वचित् प्रातिपदिकार्थ इत्याह शब्दो यदि भेदेन विवक्षा स्यात् तथा नो चेत् श्रोत्रादिभिः सिद्धोऽप्यसावर्थो अवभासते। शाब्दबोधे शब्दः अपि भासते। प्रायेण शब्दप्रयोगः अर्थबोधनाय कदाचित् शब्दमपि बोधयितुं तस्यैव शब्दस्य प्रयोगः आवश्यकः। यथा व्याकरणे अग्निशब्दाद् ठक् प्रत्ययः न तु अग्नेः अर्थात् अग्नेर्ठक् इति सूत्रेण एवं विधीयते। तत्र अग्नेः इत्यत्र उच्चारितेन अग्निशब्देन अग्निशब्दस्यैव ग्रहणं कथं स्यात्? तदर्थम् उच्यते तत्र शाब्दबोधे तादृशवाक्ये शाब्दबोधे शब्दः अपि भासते। शब्दः भासते तद्वत् विष्णु उच्चारय इत्युक्ते सति कश्चित् विष्णुशब्दम् उच्चारयति एवञ्च विष्णुशब्दस्य उच्चारणे क्लेशः नास्ति, परन्तु विष्णुशब्दस्य यः अर्थः देवभूतः तादृश पुरुषम् उच्चारणेन दर्शयितुम् उच्चारणेन प्रदर्शयितुं न शक्यते। अतः शब्दः अपि शब्दवाच्यः। तदेव वाक्यपदीये उक्तं न सोऽस्ति प्रत्ययो लोके यः शब्दानिगमादृते अनिमित्थमिव ज्ञानं सर्वं शब्देन भासते। एवञ्च अस्माकम् अनुभवे एवमस्ति। किमस्ति? तादृशः प्रत्ययः लोके नास्ति यः शब्दानिगमात् ऋते भवति। अर्थात् अस्माकं सर्वमपि ज्ञानं ततः पश्चात् शब्देन प्रतिपादयितुं शक्यते। शब्दः अनुगच्छति सर्वमपि ज्ञानम्। अन्यथा कथं परेषां कृते तादृश अर्थं बोधयितुं कश्चन शक्नोति? वयं तु यद्यत् ज्ञानम् अस्माकम् अस्ति तद् यद्यपि तथैव अन्यस्य कृते बोधयितुं न शक्नुमः, परन्तु तस्य ज्ञानम् अन्येषां कृते दातुं वयं शक्नुमः शब्दैः। अतः सर्वमपि ज्ञानं शब्देन अनुगम्यते। एवञ्च शब्दानुगमादृते कश्चन प्रत्ययः नास्ति। किञ्चन ज्ञानं नास्ति यद् शब्देन न अनुगम्यते। एवञ्च शब्दद्वारा एव ज्ञानस्य प्रतिपादनं कर्तुं शक्यते। अत एव उच्यते अनिमित्थमेव ज्ञानं सर्वं शब्देन भासते। सर्वमपि ज्ञानं शब्देन अनुमित्थं शब्देन प्रविष्टम् इव भासते। एवञ्च शब्दद्वारा एव अर्थस्य प्रतिपादनमस्ति इति भावः। एवञ्च विष्णुम् उच्चारय इत्यत्र विष्णुम् इत्युक्ते प्रायेण लोके विष्णुः इति नाम यस्य भगवतः तम् इत्यर्थः स्यात्, अथवा अपरस्य विष्णुरिति नाम अस्ति तर्हि तम् इत्यर्थः स्यात्। परन्तु
उच्चारणेन तादृशपदार्थं पुरुषविशेषं प्रदर्शयितुं वयं न शक्नुमः। पुनः किमर्थमेव उक्तं विष्णु उच्चार्य इत्यस्य आशयः विष्णु इति शब्दः उच्चारणीयः इति। तत्र विष्णुम् इति शब्दे उच्चार्ये सति विष्णु उच्चार्य इत्यत्र विष्णुशब्दं श्रुत्वा कश्चन प्रतिपद्यते विष्णु इति वर्णसमाहारः यः अस्ति श्रोत्रेण गृहीतः सः उच्चारणीयः इति। एवञ्च अर्थोच्चारण असम्भवेन शब्दस्य उच्चारण आवश्यकम्। एवञ्च शाब्दबोधे शब्दः विषयः भवति, अतः प्रातिपदिकार्थः भवति शब्दः अपि। एवञ्च पूर्वं एकं त्रिगम् एकं द्विगं त्रिगं चाथ चतुष्कं पञ्चकं तथा इत्युक्ते ततोपि अधिकतया शब्दः अपि स्वीकरणीयः। एवञ्च षट्कं प्रातिपदिकार्थः इति स्वीकर्तव्यम् एवमपि स्वीक्रियते। पुनः यदि तत्र शब्दस्य स्वीकारः न शब्देन न लिभ्यते तर्हि अन्यथा कर्तुं शक्यते वा इति लक्षणया शक्यते वा, मीमांसकानां लक्षणा अस्ति। एवञ्च यथा जातिवादे जातिग्रहणेन जात्याक्षिप्तव्यक्तेः जातिलक्ष्यस्य व्यक्तेः ग्रहणं तद्वत् शब्दे उच्चार्यते अर्थः ज्ञातः तेन अर्थेन लक्ष्यते शब्दः इति कथयितुं शक्यते वा नैव। यतः तत्र लक्षणा न सम्भवति। यदि निरूढा लक्षणा स्वीक्रियतामित्युच्यते तत्र अनादिः तत्र व्यवहारः इति स्वीक्रियते तर्हि निरूढलक्षणा तावत् शक्तिरेव। शक्त्य अनतिरेकात् निरूढलक्षणायाः। पुनः एवञ्च वैयाकरणैरपि लक्षणा इति न स्वीक्रियते, परन्तु लक्षणायाः अपरं नाम दत्तमस्ति अप्रसिद्धा शक्तिः। अप्रसिद्धा शक्तिरेव लक्षणा इति वैयाकरणाः। एवम् अस्तु नाम तत्र, परन्तु तत्र लक्षणा न सम्भवति इति एव। इदानीं जबगडदशम् उच्चारय इति कश्चित् वदति तर्हि तत्र जबगडदशम् उच्चारय इत्यत्र जबगडदश् इत्यस्य अर्थः कश्चन नास्ति, केवलं वर्णा एव। एवं तर्हि कोशेषु एकाक्षरकोशेषु अर्थः अस्ति तर्हि अपि तादृश अर्थस्य बोधनं न उद्दिष्टम् अपि। पुनः तादृश अर्थबोधः अस्माकं नास्ति, तत्र शक्तिः अपि न गृहीता अस्ति। अतः तत्र जबगडसमुच्चारे इत्यादौ शक्यस्य अग्रहणम्। एवञ्च शक्यस्य अज्ञानं तर्हि कथं तत्र शक्यसम्बन्धरूपा लक्षणा भवति। एवञ्च लक्षणायाः अपि निमित्तं नास्ति, लक्षणाग्रहः अपि न सम्भवति। अतः लक्षणा न स्वीकर्तुं शक्यते। पुनः अज्ञाताशक्तिः स्वीक्रियतामित्युच्यते तर्हि एकैकस्य वर्णस्य कश्चन अर्थः एकवर्णादीनाम् अर्थप्रतिपादकेषु कोशेषु अर्थः अस्ति तर्हि तादृश अर्थेनापि प्रयोजनं नास्ति। अज्ञातायाश्च वृत्तेः अनुपयोगात्। वृत्तिर्नाम शक्तिः यत्र, एवञ्च अज्ञाताशक्तिः अस्माकम् अर्थबोधं न जनयति। पुनः लोके गावमुच्चार्य इत्यादि भाषाशब्दानाम् अनुकरणमस्ति। प्रादेशिकभाषायां गाव इत्यस्ति इति चिन्तयतु। एवञ्च तं शब्दमुच्चारयतु इत्यस्य गावमुच्चार्येत इति प्रयोगः अस्ति। एवञ्च तत्र तादृशवाक्यस्य साधुत्वं वयं स्वीकुर्मः। साधुता
सम्प्रतिपत्तिरस्ति तत्र। एवं तर्हि कथं तस्य शब्दस्य गावमित्यस्य साधुत्वं भवति? तत्र कश्चन गाय् उच्चारय इति हिन्दीभाषायां गाय् इत्यस्ति गौः इत्यस्य गाय् उच्चारय इति कश्चित् वदति तर्हि यः शृणोति सः गाय् इति वदति। कथं तत् सम्भवति? यदञ्च गाय् उच्चार्य इति वाक्यं साधु वा न वा? तत्र गाय् इति लोके उच्चारितस्य अनुकरणं भवति। एवञ्च अनुकरणस्य साधुत्वम् अस्ति वा? अस्ति इति स्वीकर्तव्यं। परन्तु तत्र शब्दे शक्यत्वं नास्ति तर्हि कथं साधुत्वं शक्त्यभावेन कथं साधुत्वं स्यात्? अतः तत्र शक्तिः स्वीकरणीया। एवञ्च अनुकार्यस्य शब्दस्य अनुकरणशब्दस्य अर्थत्वं स्वीकृत्य एवञ्च अनुकार्यः यः शब्दः अस्ति सः शब्दः अनुकरणभूतस्य शब्दस्य अर्थः इति स्वीकर्तव्यः। एवं स्वीक्रियते तर्हि दोषो नास्ति। परनये नैयायिकनये लक्षणायाः असम्भवः अत्र। अतः शब्दस्य अर्थत्वेन शब्दः अपि स्वीकर्तव्यः। अतः षोडशापि क्वचित् प्रातिपदिकार्थः। तदेव तत्र कारिकायाम् उक्तं शब्दोऽपि यदि भेदेन विवक्षा स्यात् तदा तथा। अनुकरणस्य अनुकार्यस्य च एवं अनुकार्य अनुकरणयोः भेदेन विवक्षा यदि अस्ति तर्हि तदा शब्दः अपि तदा शब्दः तथा तथा प्रातिपदिक अर्थः भवति। तत्र कारिकायाः अर्थः भूषणसारकारेण उच्यते। यद्यनुकार्य अनुकरणयोर्भेदविवक्षा तदा शब्दोऽपि प्रातिपदिकार्थः। तत्र भेदविवक्षा अस्ति तर्हि शब्दः अनुकार्यः शब्दः अनुकरणशब्दः अनयोः भेदः अस्ति तर्हि तत्र शब्दः अपि प्रातिपदिकार्थः। यदि न भेदविवक्षा तदा श्रोत्रादिभिः उपस्थितोऽप्यर्थवत् भासते। अर्थात् श्रोत्रगृहीतः शब्दः अपि ध्वनिरूपः शब्दः यः श्रुतः सः अपि शब्दस्य अर्थ इति स्वीक्रियते। तत्र नो चेत् श्रोत्रादिभिसिद्धोऽप्यसो अर्थः अवभासते। सिद्धोऽपि इत्यत्र अभिशब्दस्य अर्थः हेतुः भवति। अपिर्हेतौ उपस्थितत्वात् भासते इत्यर्थः इति व्याख्यातम्। अर्थात् नो चेत् इत्यस्य भेदेन विवक्षा न चेत् श्रोत्रादिभिः सिद्धः उपस्थितः अर्थः एवं उपस्थितत्वात् भासते शब्दबोधे भासते। एवं अर्थद्वयमस्ति तर्हि एकस्य शब्दस्य अर्थः तस्य लौकिकः अर्थः तद्वत् शब्दः एव तत्र वर्णसङ्घातरूपकः शब्दः अपि तस्य अर्थः। तर्हि यत्र शाब्दबोधे अर्थस्य प्रतीतिः पदार्थस्य प्रतीतिः नास्ति यत्र न पदार्थस्य प्रतीतेरपेक्षया शब्दस्य प्रतीतिरावश्यकी तत्र शब्दस्य प्रतीतिः भवति। यत्र विष्णु उच्चारय इत्यादि वाक्यमस्ति तत्र वाक्ये श्रुते विष्णुशब्दस्य पदार्थः न युज्यते तर्हि तदानीम् उपस्थितः भवति विष्णुरूपः शब्दः वर्णसङ्घातरूपः शब्दः तम् उच्चारय इति अर्थम् अवगच्छति श्रोता। अयं भावः इति भूषणसारे अनुकार्य अनुकरणयोर्भेदानुकार्यस्य भेदे अनुकार्यस्य पद अनुपस्थितत्वात् तत्सिद्धये शक्तिरूपेय। शक्तिः स्वीकर्तव्या एव।
शब्दार्थयोः अभेदे प्रत्यक्षे विषयस्य हेतुत्वात् स्वप्रत्यक्षरूपां पदजन्योपस्थितिमादाय शाब्दबोधविषयता उपपत्तिरिति। यद्यप्यतिप्रसङ्गवारणाय वृत्तिजन्यपदोपस्थितिरेव हेतुः, तथाप्यत्र आश्रयतया वृत्तिमत्वस्य सत्त्वात् नानुपत्तिः। निरूपकताश्रयतया अन्यतरसम्बन्धेन वृत्तिमत एव शाब्दबोधविषयत्वं कल्प्यते इति अनवद्यम्। सम्बन्धस्य उभयनिरूप्यत्वात् पदादर्थस्येव तद्बोधकत्वेन स्वस्यापि ज्ञानसम्भवात् चेति। अत्र आशयः शाब्दबोधविषयः कः भवति? शाब्दबोधविषयः अर्थः शब्दात् वृत्त्या उपस्थितः। वृत्तिजन्योपस्थितिः तत्र हेतुः। वृत्तिः नाम शक्तिर्वा लक्षणा वा। एवञ्च अत्र वृत्त्या उपस्थितिः इत्युक्ते तत्र वृत्तिं वयं शक्तिं वयं कल्पयामः। तत्र शक्तिकल्पने वस्तुतः शब्दस्य तत्र विषयत्वरूपहेतुत्वम् अस्ति वा न वा इति तर्हि तत्र आश्रयतया वृत्तिमत्वस्य सत्त्वात् दोषो नास्ति। एवञ्च तत्र प्रायेण लोके अतिप्रसङ्गवारणाय वृत्त्या उपस्थितस्यैव शाब्दबोधे भानम् अङ्गीक्रियते। यतः खडः इत्युक्ते तदानीं खडः कुत्र आकाशे वर्तते। एवञ्च खडसम्बन्धित्वेन आकाशस्य प्रतीतिः खडशब्दोच्चारणे कस्मात् नास्ति इति तर्हि तत्र खडशब्दनिष्ठशक्त्या न जन्यते बोधः। एवञ्च वृत्त्यनुपस्थितः न भवति आकाशस्य बोधः। अतः यदि खडः इत्युक्ते सति यस्य कस्यापि आकाशस्य बोधः सम्भवति तर्हि तादृशबोधः न शाब्दबोधः। तदर्थमेव वृत्त्या उपस्थितस्यैव शाब्दत्वम् अङ्गीक्रियते, वृत्त्या उपस्थितस्य। एवञ्च तत्र निरूपकता आश्रयत अन्यतरसम्बन्धेन वृत्तिमतः एव शाब्दबोधविषयत्वं कल्प्यते। अतः दोषो नास्ति इति अत्र आशयः उक्तः। तदनन्तरं भूषणसारकारः वाक्यपदीयम् अवतारयति। ग्राह्यत्वं ग्राहकत्वञ्च द्वे शक्ति तेजसो यथा तथैव सर्वशब्दानां एते पृथगवस्थिते। तेजसः शक्तिद्वयमस्ति, द्वे शक्ति विद्येते। किं तद्? ग्राह्यत्वं ग्राहकत्वञ्च। तेजः स्वं ग्राहयति। अतः तेजः वा अग्निः अस्ति। अग्निः एवञ्च दीपः ज्वलति। तादृशदीपस्य ज्वाला स्वम् अपि अन्यान् बोधयति। तद्वत् अन्यैः बुध्यते अपि अग्निज्वाला, अग्निः तेजः अन्यैः बुध्यते। एवञ्च अग्निः ग्राह्यः अपि भवति, स्वग्राहकमपि भवति। ग्राहयति, अन्यं बोधयति इति ग्राहकः अपि अग्निः। एवञ्च अग्नेः शक्तिद्वयं वर्तते। एवमेव सर्वशब्दानां ग्राह्यत्वं ग्राहकत्वं पृथक् स्थिते भवतः। अतः शब्दः ग्राह्यः अपि भवति, ग्राहकः अपि भवति। एवं विषयत्वम् अनादृत्य शब्दैर्नार्थः प्रकाश्यते। एवञ्च शब्दः स्वविषयत्व अनादृत्य न प्रकाशते। शब्दैः अर्थः प्रकाश्यते। एवञ्च शब्दस्य अर्थप्रकाशने शक्तिः कदा भवति? यदा
शब्दस्य विषयः भवति अर्थः। शब्दस्य विषयः इत्युक्ते वृत्त्या उपस्थितः भवति तर्हि एव तादृशमर्थमेव शब्दः प्रकाशयति इति वाक्यपदीयस्य आशयः। सर्वशब्दानां ग्राह्यत्वं ग्राहकत्वम् इति शक्तिद्वयम् इत्येव उक्तमस्ति। तद् अत्र यः कोऽपि शब्दः अस्तु, गौः इति वा विष्णुः इति वा शब्दः अस्तु नाम, तदानीं यस्मिन् समये उच्चार्यते तस्मिन् समये प्रायेण पदार्थस्य बोधः भवति, लोकप्रसिद्धस्य अर्थस्य बोधः भवति। परन्तु यत्र लोकप्रसिद्ध अर्थः न युज्यते, विष्णु उच्चारय, गाम् उच्चारय इत्यादि स्थानेषु तत्र शब्दः अपि अर्थात् ध्वनिरूपः शब्दः, वर्णादियुक्तः शब्दः एव प्रतीयते अर्थत्वेन इति आशयः प्रतिपादितः। पुनः भूषणसारकारः प्रसङ्गात् अनुगार्य अनुकरणयोः अभेदपक्षे साधकमाह। अभेदपक्षे भूषणसारकारः वदति प्रसङ्गात् अनुगार्य अनुकरणयोः अभेदपक्षे साधकम् आह। अत एव गिवित्याह भूसत्तायाम् इतीदृशं न प्रातिपदिकं नापि पदं साधुतु तत्स्मृतं। पदं साधुतु तत्स्मृतं। लोके व्यवहारः अस्ति गिवित्याह। गिवित्याह तत्र गो इति आह गिवित्याह। गो इति उच्चारितं। तत्र गो इत्यस्य कथम् अत्र साधुत्वम् इति चिन्ता अस्ति। यतः पदं नास्ति, सुबन्तं नास्ति अथवा तिङन्तं नास्ति, तादृशपदत्वं नास्ति। एवं तर्हि अयं गिवित्याह इत्यस्य वाक्यस्य साधुत्वम् अस्ति वा? तत्र पदं गो इति पदं साधु वा न वा इति चिन्ता अस्ति। एवं किं भूसत्तायाम् इति अस्माकं धातुपाठे भू इति उच्चारितं। भू इत्यत्र विभक्तिप्रत्ययः कश्चन नास्ति, सुप् वा तिङ् वा नास्ति। एवञ्च भू इत्यस्य तत्र साधुत्वम् अस्ति वा? एवञ्च असाधुशब्दस्य प्रयोगः न इष्यते। आचार्येण भू इति उच्चारितं, कथं साधु भू इति? एवम् अनुकरणशब्दाः लोके कश्चन गो इति उच्चारयति, तस्य अनुकरणशब्दः अत्र गो इत्याह इत्यत्र गो इति अनुकरणशब्दः। तद्वत् तिङन्तादिस्थलेषु शब्देषु, तिङन्तेषु वा कृदन्तेषु वा विद्यमानस्य धातोः अनुकरणमेव अत्र भू इति। एवञ्च अनुकरणशब्दाः अनुकार्यात् न भिद्यन्ते, अतः तेषाम् अर्थवत्वात् व्यभावात् अर्थवत्वादि नास्ति। एवञ्च अनुकरणशब्दाः अनुकार्यात् न भिद्यन्ते तर्हि कथं तत्र अर्थवत्वम् इति चिन्ता अस्ति। अर्थः नास्ति तर्हि इदानीं कश्चन अनुकरोति शब्दं, तर्हि तत्र अनुकार्यस्य शब्दस्य अनुकरणशब्दाः अनुकार्यात् न भिद्यन्ते, अतस्तेषाम् अर्थवत्वाद्यभावात् अर्थवत्प्रत्ययित्याद्यप्रवृत्तौ न पदत्वं न वा प्रातिपदिकत्वम् अथ च साधुत्वम् इत्युपपद्यते। तत्र
लोके शब्दाः सन्ति, व्यवहारे शब्दाः सन्ति, तेषां अस्माकं रीत्या तेषाम् अनुकरणशब्दानाम् अर्थाः न सन्ति, तर्हि तत्र कथम् अर्थवत्वं नास्ति इति कृत्वा अर्थवत्वाभावात् अर्थवदसाधुरप्रत्ययप्रातिपदिकमिति प्रातिपदिकसंज्ञा न स्यात्, परन्तु साधुत्वम् अस्ति, साधुत्वम् अस्ति। एवं लोके एवमपि स्वीकर्तव्यं, यत्र अनिकार्य अनुकरणयोः अभेदपक्षं स्वीकुर्मः, तत्र अनिकार्यशब्दः अनुकरणस्य वाक्यः एवमेव अस्ति, अन्यथा तत्र तस्य अर्थवत्वं नास्ति। लोकेपि शब्दानाम् अनुकरणं वयं कुर्मः, काकशब्दस्य अनुकरणं कुर्मः, तस्य शब्दस्य अर्थः अस्ति वा? नास्ति। पुनः अनुकार्यस्य यः अर्थः नास्ति इति कृत्वा अनुकरणस्यापि सः अर्थः नास्ति। एवं तर्हि किं भवति? साधुत्वम् अस्ति एव इति स्वीक्रियते। अन्यथा प्रत्ययः परश्च अपदं न प्रयुञ्जूत इति निषेधात् तादृशनिषेधलङ्घनाद् असाधुतापत्तिः। एवञ्च गवित्येवाः इति प्रयोगस्य, भूसत्तायाम् इति प्रयोगस्य च असाधुत्वं स्यात्। किं कारणं? प्रत्ययः परश्च इत्यादि शास्त्रेण तत्र प्रत्ययः परः भवितुमर्हति। एवञ्च तेपि प्रत्ययाः तत्र स्थापनीयाः, तदनन्तरं पदं करणीयम्, एवञ्च पदमेव प्रयोक्तव्यम् इत्यस्ति। तादृशपदप्रयोगस्यैव साधुत्वमस्ति। परन्तु अत्र प्रातिपदिकत्वमेव नास्ति इति कृत्वा तादृश व्यवस्था अत्र नास्ति। एवञ्च तस्य अनुकरणस्य विभक्त्यादियोगः नास्ति, एवमपि तत्र असाधुत्वं नास्ति इति स्वीक्रियते। एवञ्च अनुकार्य अनुकरणयोः अभेदपक्षे अनुकरणशब्दस्य अर्थाभावेपि प्रयोगे असाधुता नास्ति इति आयातम्। अथ भूषणसारे समासशक्तिनिर्णयः। भूषणसारकारः समासान् विभजते। सुपां सुपा तिङा नाम्ना धातुनाथ तिङां तिङा सुबन्ते नेति च ज्ञेयः समासः षड्विधो बुधैः इति भाष्यकारमतानुसारेण तत्र समासस्य विभागान् भूषणसारकारः कारिकाम् उद्धृत्य प्रतिपादयति। भूषणसारकारस्य वाक्यमेव समासान् विभज्यते इति। पुनः सः सुपां सुपा इत्यादि उदाहरति। इति कारिकाम् उदाहरति। सुपां सुपा तिङा नाम्ना धातुना अथ तिङां तिङा सुबन्ते नेति च ज्ञेयः समासः षड्विधो बुधैः। सुपां सुपा पदद्वयमपि सुबन्तं। सुप्प इत्युक्ते सुबन्तं, प्रत्ययग्रहणे तदन्ताः ग्राह्याः। एवञ्च सुपां सुबन्तानां सुपा सुबन्तेन समासः। तत्र समासे
पूर्वपदम् उत्तरपदम् इति द्वयमपि सुबन्तम्. उदाहरणं राजपुरुषः. इदानीं समासः तत्र विहितः, तत्पुरुषादिसमासाः विहिताः. तत्र सुबां सुबा इति समासः. सुबन्तस्य सुबन्तेन समासः. पूर्वपदमपि सुबन्तं. राज्ञः पुरुषः, राज्ञः इति सुबन्तं, पुरुषः इति सुबन्तम्. एवञ्च सुबन्तस्य सुबन्तेन समासः राजपुरुषः इति. सुबां तिङ, सुबन्तानां तिङन्तेन समासः. यत्र पूर्वपदं सुबन्तम्, उत्तरपदं तिङन्तम्. उदाहरणं पैर्यभूषत्. परि अभूषत् अनयोः समासः. पूर्वपदं सुबन्तं भवति, उत्तरपदं तिङन्तं भवति. तद्वत् अनुव्यचलत्. पूर्वपदं सुबन्तम्, उत्तरपदं तिङन्तं. तत्र वार्तिकात् समासः, वार्तिकेन समासः. गतिमतोदात्तवता तिङापि समासः इति वार्तिकात् तत्र समासः. सुपां सुपा इति तर्हि सः सुपा इति सूत्रस्य समासविधायकेषु सूत्रेषु अनुवर्तनात् अत्र समासः तादृशैः सूत्रैः न भवति. अतः वार्तिकमस्ति. गतिमतोदात्तवता, गतिमता उदात्तवता तिङापि समासः इति उदाहरणम् एव तत्र उक्तमस्ति. पैर्यभूषत्, अनुव्यचलत्. सुबां नाम्ना समासः. सुबन्तानां नाम्ना प्रातिपदिकेन समासः. नाम इत्युक्ते प्रातिपदिकम्. उदाहरणं कुम्भकार इत्यादिः. कुम्भं करोति इति विग्रहं कृत्वा कुम्भकारः इति वयं वदामः. तत्र उपपदमतिङ्य इति समासः. स च गतिकारकोपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषया भवति. सुबुत्पत्तेः प्राक्. कर्मण्यन्न इति सूत्रेण कर्मण्युपपदे धातोः अण् प्रत्ययः कृत् विधीयते. तत्र उपपदम् अतिङ्य तत्त्वपदं सप्तमीस्थमिति कर्मणि इति सप्तम्यन्तेन यदुक्तं तद् उपपदं भवति. एवं कुम्भ इत्युपपदम् उपपदस्य अतिङन्तेन समासः, तिङन्तेन समासः न भवति. पुनः तत्र अण् प्रत्ययः भवति. अण् प्रत्ययः भवति तर्हि कार इत्यागच्छति अण् प्रत्ययान्तं. ततः विभक्त्युत्पत्तेः प्राक् एव कुम्भाङ्गस् इत्यस्य कार इत्यनेन समासः. अत्र उत्तरपदे सुबुत्पत्तेः प्राक् इत्येव अर्थः. गतिकारकोपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इत्यत्र सुबुत्पत्तेः इत्यस्य आशयः उत्तरपदे सुबुत्पत्तेः प्राक् इत्येव. पूर्वपदे सुबुत्पत्तिः भवति. अन्यथा क्रीतशब्दस्य चर्मणा इत्यनेन समासः भवति. तत्र चर्मणा चर्मन् टा इति स्थिते एव समासः भवति. तत्र सुबुत्पत्तिरस्ति. क्रीतशब्दे सुबुत्पत्तिः नास्ति.
चर्मटा क्रीत इत्यत्र समासः भवति। यदि पूर्वदेपि सुबुत्पत्तेः प्राक् समासः भवति इत्युच्यते तर्हि तत्र चर्मनित्यस्य पदत्वं नास्ति, पदान्तत्वाभावात् नकारस्य लोपः अपि नास्ति। न लोपप्रातिपदिकान्तस्य कदा भवति, पदान्तत्वे एव भवति। एवञ्च तत्र नकारलोपः अस्तु इति कृत्वा परिभाषायां प्राक् सुबुत्पत्तेः इत्यस्य आशयः उत्तरपदे सुबुत्पत्तेः प्राक् इति। अनन्तरं सुबां धातुना समासः। उत्तरपदं धातुमात्रं न सुप्तिङन्तं, पूर्वपदं सुबन्तं भवति, परन्तु उत्तरपदं तु केवलः धातुः, तत्र सुबन्तं नास्ति, तिङन्तं नास्ति। समासे कृते एव पुनः समासादेव विभक्तिः भवति। उदाहरणं किं? कटप्रूः, आयतस्तूः। तत्र किप् वचि प्रच्छायतस्तु कटप्रू जुश्रीणां दीर्घश्च इति वार्तिकात् तत्र समासद्वारा किप् प्रत्ययः भवति, दीर्घश्च भवति, एवञ्च तत्र समासोऽपि भवति। तत्र कटं वा कटे वा प्रवते कटप्रूः। कटप्रूः इति कस्यचन क्षुद्रजन्तोः नाम। तद्वत् कृमिविशेषस्य नाम। तद्वत् आयतस्तूः। आयतस्तूः इत्यत्र आयतं स्तौति, आयतं स्तौति इति आयतस्तूः। आयतः आयतं दीर्घं यथा स्यात् तथा स्तौति इति वा तद्वत् विशेषेण स्तूयते इति वा स्तौति इति वा अर्थः स्वीकर्तव्यः। एवञ्च स्तुतिपाठकः प्रशस्तिकर्ता आयतस्तूः। तत्र कटप्रूः इत्यत्र प्रू इति धातुः एव समासस्य उत्तरपदम्। आयतस्तूः इत्यत्र स्तू इति धातुः एव उत्तरपदम्। एवम् एव सुबां धातुना समासः। तिङां तिङा समासः। पिबत खादत, पचत भृज्यत, खादत मोदत इत्यादिः। तत्र आख्यातम् आख्यातेन क्रियासासत्ये इति मयूरव्यंसकाद्यन्तर्गणसूत्रात् समासः। मयूरव्यंसकादिगणे एव उच्यते। मयूरव्यंसकादेश्च इति समासः। तत्र अन्तर्भूताः शब्दाः अन्यैः सूत्रैः प्रायेण साधयितुं न शक्याः। एवञ्च तत्र तादृशशब्दाः मयूरव्यंसकादिगणे अन्तर्भूताः। तस्मिन् गणे एव आख्यातम् आख्यातेन, आख्यातं नाम तिङन्तम्, अतः तिङन्तस्य तिङन्तेन समासः। क्रियासाधत्ये सन्ततम् एवं भवति तर्हि, क्रिया भवति तर्हि। एवञ्च पिबत खादत, पिबत खादत इत्यादि
शब्दाः यत्र निरन्तरम् उच्चार्यन्ते यत्र सहभोजनं सग्धिः भवति तत्र एतादृशशब्दाः श्रूयन्ते सदा सततं शब्दाः श्रूयन्ते एवञ्च सा क्रिया एव पिबत खादत एवं पचता भृज्यता इति यत्र निरन्तरमस्ति सा क्रिया पचता भृज्यता इति समासेन बोध्यते एवमेव खादत खादत मोदत इत्यादि लोके अस्ति प्रयोगः एतादृशप्रयोगाणां साधुत्वम् आवश्यकम् अत एव तिङां तिङा इति तत्र उक्तमस्ति पुनः पूर्वपदं तिङन्तम् उत्तरपदं सुबन्तं जहि स्तम्भः जहि कर्मणा बहुलमाभीक्ष्णे कर्तारञ्च अभिदधाति इति मयूरव्यंसकादिगणे सूत्रमस्ति गणसूत्र अन्तर्गणसूत्रमस्ति तेन अन्तर्गणसूत्रेण इदानीं जहि स्तम्भम् इति यः उच्चार्यति सः जहिस्तम्भः एवं जहिजोडः इत्यादि उदाहरणानि सन्ति एतादृशसमासस्य यस्मिन् समासे तिङन्तं पूर्वपदं जहि इति तिङन्तमस्ति स्तम्भमिति उत्तरपदं सुबन्तं जहि इति तिङन्तं पूर्वपदम् एवं षड्विधः समासः उक्तः षड्विधः सुभां सुभा तिङा नाम्ना धातुना पुनः तिङां तिङा सुबन्तेन इति षड्विधः समासः उक्तः अयं षड्विधोऽपि समासः सहसुभा इत्यत्र योगविभागेन भाष्ये व्युत्पादितः स्पष्टः शब्दकौस्तुभादौ सहसुभा इति सूत्रं सहसुभा इति सूत्रस्य योगविभागं कृत्वा योगविभागः इत्युक्ते सूत्रस्य विभागः अष्टाध्याय्याः योगः अवयवः भवति सूत्रं तादृशयोगस्यापि विभागः योगविभागः तादृशयोगविभागः किमर्थः इष्टसिद्ध्यर्थं कतिपय इष्टसिद्ध्यर्थं योगविभागः क्रियते अत्र योगविभागः भवति सहसुपा इत्यस्य योगविभागेन किं साध्यते सुबन्तं सह अन्येन सह समर्थेन सह समस्यते एवं तर्हि तत्र सुबन्तेनापि भवितुमर्हति तिङन्तेनापि भवितुमर्हति पुनः तत्रापि किं योगविभागस्य कतिपय इष्टसाधनत्वात् यत्र सुबन्तं पूर्वं तत्रापि साधयितुं शक्यते एतादृशरीत्या बहुनं साधयितुं शक्यते अतः एते सर्वे समासाः षड्विधाः समासाः भाष्ये व्युत्पादिताः प्रतिपादिताः विवरणं शब्दकौस्तुभादौ स्पष्टमस्ति एवञ्च यस्य समासस्य अन्यत् लक्षणं नास्ति तस्य इदं लक्षणं भविष्यति इति भाष्यकारेण उक्तत्वात् षड्विधोऽयं समासः सहेति योगविभागेन साधितः इति भावः सः इति योगविभागेन
एते षड्विधाः समासाः साधिताः सुबन्तस्य सुबन्तेन तिङन्तेन सुबन्तस्य प्रातिपदिकेन सुबन्तस्य धातुना तिङन्तस्य तिङन्तेन तिङन्तस्य सुबन्तेन च एतत् इदानीं भाष्यकारस्य मतेन साधितम्